संस्कृतस्ते गंगा प्रवहति, संस्कृतस्ते गंगा प्रवहति। प्रिय संस्कृत मित्राणी, नमः संस्कृताय। पारायण गंगा के आज के एपिसोड में हम लोग पूर्व मेघदूत का पारायण करेंगे। महाकवि कालिदास विरचितम् मेघदूतम्। कश्चित् कान्ता विरह गुरुणा स्वाधिकारात् प्रमत्तः शापेनास्तं गमित महिमा वर्षभोगेण भर्तुः यक्षचक्रे जनकतनया स्नानपुण्योदकेषु स्निग्धच्छाया तरुषु वसतिं रामगिर्याश्रमेषु तस्मिन्नद्रौ कतिचिद् बला विप्रयुक्त सकामी नीत्वा मासान् कनकवलय भृंशरिक्त प्रकोष्ठः आषाढस्य प्रथम दिवसे मेघमाश्लिष्ट सानुं वप्रक्रीडा परिणत गज प्रेक्षणीयं ददर्श तस्य स्थित्वा कथमपि पुरः कौतुकाधान हेतोः अन्तर्वाष्पश्चिरमनुचरो राजराजस्य दध्यौ मेघालोके भवति सुखिनो अन्यथा वृत्ति चेतः कण्ठाश्लेष प्राणायिनी जने किं पुनर्दूर संस्थे प्रत्यासन्ने न भासि दयिता जीवितालम्बनार्थी जीमुतेन स्वकुशलमयीं हारयिष्यन् प्रवृत्तिम् सप्रत्यग्रैः कूटजकुसुमैः कल्पितार्घाय तस्मै प्रीतः प्रीते प्रमुखवचनम् स्वागतं व्याजहार धूमज्योतिः सलिलमरुतां सन्निपाता क्व मेघः सन्देशार्था क्व पटुकरणैः प्राणिभिः प्रापणीयाः इत्यौत्सुक्यादपरिगणयन् गुह्यकस्तं ययाचे कमर्ता हि प्रकृतिकृपणा चेतना चेतनेषु जातं वंशे भुवनविदिते पुष्करावर
त्वां प्रकृति पुरुषं कामरूपं मघुनः तेनार्थे त्वं त्वयि विधिवशात् दूरबन्धुर्गतोऽहम् याच्यामो घा वरमधिगुणे नाथ मे लब्धकामा संतप्तानां त्वमसि शरणं तत्पयोदप्रियायाः संदेशं मे हर धनपति क्रोधविश्लेषितस्य गन्तव्याते वसतिरलका नाम यक्षेश्वराणां वायोद्यानस्थितहरशिरश्चन्द्रिकाधौतहर्म्या त्वमरूढं पवनपदवीं उद्गृहीतालकान्ताः प्रेक्षिष्यन्ते पथिकवनिता प्रत्ययादाश्वसत्यः कः सन्नद्धे विरह विधुराम् त्वयोपेक्षेत जायाम् न स्यादन्योऽप्यहमिव जनो यः पराधीन वेत्ति ताञ्चावशं दिवसगणना तत्परामेकपत्नी अव्यापन्नाम् अविहतगतिर् द्राक्षसी भ्रातृजायाम् आशाबन्धः कुसुमसदृशम् प्रायशो ह्यङ्गनानाम् सद्यः पाति प्रणयि हृदयम् वे प्रयोगे रुणद्धि मन्दं मन्दं नुदति पवनः चानुकूलो यथा त्वां वमश्चायं नदति मधुरम् चातकस्ते सगन्धः गर्वाधान क्षणपरिचयान् नूनमाबद्धमाला सेवेष्यन्ते नयन सुभगम् खे भवन्तम् बलाकाः कर्तुं याच प्रभवति महीम् उच्छिलीन्द्रामवन्ध्याम् तच्छ्रुत्वा ते श्रवणसुभगम् गर्जितं मानसोत्काः आकैलासाद् विसकिसलय छेदपाथेयवन्तः सम्पच्यन्ते नभसि भवतो राजहंसा
सहाया अपेक्षस्व प्रिय सखमम तुंगमालिंग्य शैलम वंद्य पुंसाम रघुपति पदै अंकितम मेखलासु काले काले भवति भवतो यस्य संयोगमेत्य स्नेह व्यक्ति चिर विरहजम् मुञ्चतो बाष्पमूषम् मार्गं तावत् श्रेणु कथयतः त्वत्प्रयाणानुरूपम् संदेशं मे तदनुजलद श्रोष्यसि श्रोत्रपेयम् खिन्नः खिन्नः शिखरिषु पदम् न्यास्य गन्तासि यत्र क्षीणः क्षीणः परिलघुपयः श्रोतसाञ्चोपभुज्य अद्रे शृङ्गम् हरति पवनः किं स्विदेत्युन्मुखीभिः दृष्टोत्साहश्चकितचकितम् मुग्धसिद्धाङ्गनाभिः स्थानदस्मात् सरसनिचूलात् उत्पतोदं मुखाखम् दिङ्गागानां पथि परिहरन् स्थूलहस्तावलेपान् रत्नछाया व्यतिकर इव प्रेक्ष्य मे तत्पुरस्तात् वल्मीकाग्रात् प्रभवति धनुष् खण्डमाखण्डलस्य येन श्यामं वपुरति तराम् कान्तिमापत्स्यते ते बर्हिणेव स्फुरितरुचिना गोपवेशस्य विष्णो नमः संस्कृताय वैयायातम् कृषिफलमिते भ्रूविलासानभिज्ञैः प्रीतिस्निग्धैर्जनपदवधू लोचनैपीयमानः सद्यः शिरोत्कषणसुरभि क्षेत्रमारुह्यमालम् किञ्चित् पश्चात् व्रजलघुगतिर् भूय एवोत्तरेण त्वमसार प्रशमितवनो पप्लवं साधुमूर्ध्ना वक्षत्यध्वश्रमपरिगतम् सानुमानाम्रकूटः
न क्षुद्रोऽपि प्रथम सुकृता पेक्षया संश्रयाय प्राप्ते मित्रे भवति विमुखः किं पुनर्यस्तथोच्चैः छन्नोपान्तः परिणतफल ज्योतिभिकाननाम्रैः त्वय्यारूढे शिखरमचलः स्निग्धवेणी सवर्णे नूनं यास्यत्यमरमिथुना प्रेक्षणीयामवस्थां मध्येष्यामः स्तनैव भुवः शेषविस्तारपाण्डुः स्थित्वा तस्मिन् वनचरवधो भोक्तकुञ्जे मुहूर्तम् तोयोत्सर्गद्रुततरगतेस्तत्परं वर्त्मतीर्णः रेवां द्राक्षस्युपलविषमे विन्ध्यपादे विशीर्णां भक्तिच्छेदैरिव विरचितां भूतिमङ्गे गजस्य तस्यास्तिक्तैर्वनगजमदैर्वासितं वान्तवृष्टिः जम्बुकुञ्जप्रतिहतरयम् तोयमादाय गच्छे अन्तःसारं घनतुलयितुं नानिलाशक्ष्यति त्वां रिक्तः सर्वो भवति हि लघुः पूर्णता गौरवाय नीपं दृष्ट्वा हरितकपिशं केसरैरर्धरूढैः आविर्भूत प्रथममुकुलाः कन्दलीश्चानुकच्छं जग्ध्वारण्ये स्वाधिकसुरभिं गन्धमाघ्राय चोर्व्याः सारङ्गास्ते जललवमुच सूचयिष्यन्ति मार्गम् अम्भोविन्दो ग्रहणचतुरान् चातकान् वीक्षमाणाः श्रेणीभूताः परिगणनया
निर्देशन्तो बलाका त्वामसाध्यस्तनित समये मानयिष्यन्ति सिद्धा सोत्कम्पानि प्रियसहचरी संभ्रमालिंगितानि उत्पश्यामि द्रोतमापि सखे मत्प्रियार्थं यासो कालक्षेपं ककुभसुरभौ पर्वते पर्वते ते शुक्लापांगैः सजलनयनैः स्वागतीकृत्य केकाः प्रत्युद्याताः कथमपि भवान् गन्तुमाशो व्यवस्ये पाण्डुच्छायो पवनावृतयः केतकैसु चि भिन्नैः निडारम्भैर्गृहबलिभुजाम् आकुलग्रामचैत्याः त्वय्यासन्ने परिणतफल श्याम जम्बुवनान्ताः सम्पत्स्यन्ते कतिपयदिन स्थायि हंसादशार्णा तेषां दीक्षो प्रथित विदिशा लक्षणां राजधानी गत्वा सद्यः फलमाविकलं कामुकत्वस्य लब्धा तीरोपान्तस्तनितसुभगं पश्यसि स्वादु यस्मात् सभ्रुभङ्गं मुखमिव पयो वेत्रवत्याश्चलोर्मि नीचैराख्यं गिरिमधिवसे तत्र विश्रामहेतो त्वत्सम्पर्कात् पुलकितमिव प्रौढपुष्पैकदम्बैः यः पण्यस्त्री रतिपरिमलो गारिभिर्नागराणाम् उद्यमानि प्रथयति शिला वीष्मभिर्यौवनानि विश्रान्ताः सन् व्रजवननदी तीरजातानि सिञ्चन्
उद्यानानां नवजलकणैर् यूथिकाजालकानि गण्डस्वेदापनयनरुजा क्लान्तकर्णोत्पलानां छायादाना क्षणपरिचिता पुष्पलाविमुखानां वक्रः पन्थायदपि भवता वक्रः पन्थायदपि भवता प्रस्थितास्योत्तरा सौधोत्संग प्रणय विमुखो सौधोत्संग मास्म भूरो जैन्या मास्म भूरो वेद्योद्धाम स्फुरित चकितै तत्र पौराङ्गनानां तत्र पौराङ्गनानां लोलापाङ्गै यदि न रमसे लोलापाङ्गै लोचनैर्वञ्चितोषि लोचनैर्वञ्चितोषि लोलापाङ्गैर्यदि न रमसे लोचनैर्वञ्चितोषि लोचनैर्वञ्चितोषि विचिक्षोभास्तनितविहगा विचिक्षोभास्तनितविहगा श्रेणिकाञ्चिगुणाया संसर्पन्त्यास्खलितसुभगं संसर्पन्त्यास्खलितसुभगं दर्शितावर्तनाभे दर्शितावर्तनाभे निर्विन्ध्याया पथि भवरसा भ्यन्तरा सन्निपात्य स्त्रीणामाद्यं प्रणय वचनम् श्रेणामाद्यं विभ्रमो हि प्रियेषु विभ्रमो हि प्रियेषु वेणीभूता प्रतनुसलीला वेणीभूता सावतीतस्य सिन्धुः पाण्डोच्छाया तटरुहतरु पाण्डोच्छाया तट
भ्रंशभिर्जीर्ण सौभाग्यंते सुभगवीरा वस्थया व्यंजयन्ति कार्शम येन त्यजति विधिना कार्शम येन त्यजति विधिना सत्वयैवो पोपाद्याः सत्वयैवो पोपाद्याः कार्शम येन त्यजति विधिना कार्शम येन त्यजति विधिना सत्वयैवो पोपाद्याः प्राप्यावन्ते उदयनकथा प्राप्यावन्ते उदयनकथा कोविदग्रामवृद्धां कोविदग्रामवृद्धां पूर्वोद्दिष्टां अनुसरपुरी गुरुदिष्टानुसरपुरी श्रीविशालां विशालां श्रीविशालां विशालां स्वल्पीभूते सुचरितफले स्वल्पीभूते सुचरितफले स्वर्गेणाङ्गताणां स्वर्गेणाङ्गताणां शेषैकूर्यै ऋतमिव दिवा शेषैकूर्यै कान्तिमात्खण्डमेकम् दीर्घीकुर्वन् पटुमदकलम् दीर्घीकुर्वन् कूजितं सारसानां कूजितं सारसानां प्रत्युषेषु स्फुटितकमला प्रत्युषेषु स्फुटितकमला मोदमैत्री कषायः मोदमैत्री कषायः यत्र स्त्रीणां हरति सुरत यत्र स्त्रीणां हरति सुरत ग्लानिमङ्गानुकूलाः क्षिप्रवाताः प्रियतम इव क्षिप्रवाताः प्रियतम इव प्रार्थना चाटुकारः बोले हारांस्तारांस्तरलगुटिकान् को
शंख शूति कोटि सस्पर्श्यामान् मरकतमणि उन्मयूखा प्ररोहान् दृष्ट्वा यस्यां विपणि रचितां वेद्रुमाणां च भङ्गान् संलक्षन्ते सलिलनिधयः संलक्षन्ते सलिलनिधयः तोयमात्रावशेषा प्रद्योतस्य प्रिय प्रद्योतस्य प्रियदुहितरम् चल गया वात्सराजो त्रजंहे हैमं तालद्रुमवनमभूत् हैमं ताला अत्र तस्यैव राज्ञः अत्रोद्भ्रान्तः किल नलगिरिः स्तम्भमुत्पाट्य दर्पा स्तम्भमुत्पाट्य दर्पा इत्यागन्तुं रमयति जनो यत्र बन्धूनभि पत्र श्यामादिनकारहय पत्र श्यामादिनकारहय स्पर्धिनो बड़ा बाला शैलोदग्रास्त्वमिव करिणो शैलो वृष्टिमन्ता प्रभेदात् योधाग्रण्यः प्रतिदशमुखम् योधाग्रण्यः प्रतिदशमुखम् संयुगे तस्थिवांसाः संयुगे तस्थिवांसाः प्रत्यादिष्टा भरणरुचयः चन्द्रहासव्रणाङ्कै चन्द्रहासव्रणाङ्कै भर्तो कण्ठ छविरिति गणै सादरं वीक्षमा
यम यायास त्रिभुवन गुरो पुण्यम यायास त्रिभुवन गुरो धाम चंडीश्वरस्य धाम चंडीश्वरस्य धूतो ध्यानम कुवलय रजो भूतो ध्यानम कुवलय रजो गंधिभिर्गंधवत्या तोया क्रीडा निरत युवते स्नानतीर्मरुद्भिः स्नानतीर्मरुद्भिः अप्यन्यास्मिन् जलधर स्थाताव्यन्ते नयन विषयम् यावदते दिमानु कुर्वन् संध्या परिपटतां शूलेन श्लाघनीयां पदन्यासै क्वाणि तरसनास् पदन्यासै क्वाणि तरसनास् तत्र लीलावधूतै रत्नछाया खचितवलिभिः चामरैक्लान्तहस्ता वेश्यास्त्वातो नखपदसुखां वेश्यास्त्वातो नखपदसुखां प्राप्य वर्षाग्रबिन्दुं प्राप्य वर्षाग्रबिन्दुं अमोक्ष्यन्ते त्वयि मधुकर अमोक्षन्ते त्वयि मधुकर श्रेणी दीर्घान् कटाक्षान् श्रेणी दीर्घान् कटाक्षान् बोले पश्चादो चैर् भुजतरुवनम् पश्चादो मण्डलेनाभिलीनः सांध्यं तेजः प्रतिनवजपा सांध्यं तेजः प्रतिनवजपा पुष्परक्तं दधानः नृत्यारम्भे हर पशुपते नृत्यारम्भे
गच्छन्ति नाम रमण वसतिं गच्छन्ति नाम वसतिं योषितां तत्र नक्तम् योषितां तत्र नक्तम् रुद्धालोके नरपति पथे रुद्धालोके नरपति पथे सोचि भेद्यैस्तमो भीः सोचि भेद्यैस्तमो भीः सौदामन्या कनक निकषा सर्गस्तनित मुखरो मास्म भूर्विक्लवास्ता बुलतांकस्यांशि भवनावलभो तांकस्यांशि भवनावलभो सुप्त पाराव नित्वारात्रिं चिरविलसनात् कलत्राह दृष्टे सूर्ये पुनरपि भवान् दृष्टे सूर्ये पुनरपि भवान् अध्वखे वाहये दध्वशे मन्दायन्ते न खलु सुहृदां मन्दायन्ते न खलु सुहृदां अभ्युपेतार्थकृत्या तस्मिन् काले नयन सलिलम् तस्मिन् काले नयन सलिलम् योषितां खण्डितानां योषितां खण्डितानां शान्तिं नेयं प्रणयि भिरतो वर्त्मा भानो त्यजाशु प्राले आश्रम कमलवदना कमल
हर्तुं नलिन्याः प्रत्यावृत्तः त्वयि कररुधि स्यादनल्पाभ्यसूयः गम्भीराया पयसि सरितः चेतसि व प्रसन्ने चेतसि व प्रसन्ने छायात्मापि प्रकृति सुभगो छायात्मापि प्रकृति सुभगो लप्स्यते ते प्रवेशम् लप्स्यते ते प्रवेशम् तस्मादस्या कुमुद विशदान् अर्हसि त्वं न धैर्यात् अर्हसि त्वं न धैर्यात् मोघी कर्तुं चटुलशफरो मोघी कर्तुं चटुलशफरो वर्तन प्रेक्षितानि वर्तन प्रेक्षितानि मोघी कर्तुं चटुलशफरो मोघी कर्तुं चटुलशफरो वर्तन तस्याः किञ्चित् करधृतमिव तस्याः किञ्चित् करधृतमिव प्राप्तवानीरशाखम् प्राप्तवानीरशाखम् हृत्वा नीलम् सलिलवसनम् हृत्वा नीलम् सलिलवसनम् मोक्तरोधो नितम्बम् मोक्तरोधो नितम्बम् प्रस्थानन्ते कथमपि सखे प्रस्थानम् लम्बमानस्य भावि लम्बमानस्य भावि ज्ञाता स्वादो विवृतजघनां ज्ञाता स्वादो विवृतजघनां को विहातुम् समर्था को विहातुं समर्था बोले त्वन्नेष्यन्दो च्वसित वसुधा त्वन्नेष्यन्दो च्वसित वसुधा गन्धसम्पर्करम्याः गन्धसम्पर् श्रोतोरन्ध्राध्वानित सुभगम् श्रोतोरन्ध्राध्वानित सुभगम् दन्तिभिः
पीयमानाः नीचैर्वास्यत्युपजिगमिषो देवपूर्वं गिरिन्ते शीतो वायुः परिणमयिता शीतो वायुः परिणमयिता काननो दुम्बराणां पुरतत्र स्कन्दं नियत वसतिं तत्र स्कन्दं पुष्पमेघीकृतात्मा पुष्पसारैष्णपयतु भवान् पुष्पसारैष्णपयतु भवान् व्योमगङ्गाजलार्द्रै रक्षहेतोर्नवशशिभृता वासवीनां च मूनां अत्यादित्यं भूतवः मुखे अत्यादित्यं भूतवः मुखे संभृतं तद्धि तेजः यस्य वर्हं भवानी यस्य वर्हं भवानी पुत्र प्रेम्णा कुवलय दल पुत्र प्रेम्णा कुवलय दल प्रापि कर्णे करोति धौतापाङ्गं हरशशिरुचा धौतापाङ्गं हरशशिरुचा पावकेस्तं मयूरं पावकेस्तं मयूरं पश्चादद्री ग्रहण गुरुभि गर्जितैर्नर्तये था आराध्यैनं श्रवणभवम् आराध्यैनं देवमुल्लङ्घिताध्वा देवमुल्लङ्घिताध्वा सिद्धद्वन्द्वैर्जलकणभयात् सिद्धद्वन्द्वैर्जलकणभयात् व्यालम्बे था
सुरभितनया व्यालम्बे था लम्भजामानयेशन श्रोतो मूर्त्या भुवि परिणतां श्रोतो मूर्त्या भुवि परिणतां रन्ति देवस्य कीर्तिम् बोले त्वय्यादा जलमवनते त्वय्यादातुं शार्गिणो वर्णचौरे तस्याः सिन्धो पृथुमपि तनुं तस्याः सिन्धो पृथुमपि तनुं दूरभावात् प्रवाहम् प्रेक्षिष्यन्ते गगनगतयो एकं मुक्ता गुणमिव भुवा राजन्यानां शीतसरसते
बोले हित्वाहालां अभिमतरसां रेवती लोचनांकां बंधो प्रीत्या समर विमुखो बंधो प्रीत्या समर विमुखो लांगलियासिसेवे कृत्वातासां अभिगमम पां सौम्य सारस्वतीनां सौम्य सारस्वतीनां अन्तः शुद्धस्त्वमपि भवति वर्णमात्रेण कृष्ण श्रृंगे निशंक
शुभम शुभ्रत्रिनयन वृखो शुभम शुभ्र खात पंगोपमेयं तंचेद्वायौ सरति सरलस्तंचेद्वायौ सरति सरलस् स्कन्ध संघ जन्मा संघ संघ जन्मा बाधे तोल्का क्षपित चमरी बाधे तोल्का बाल भारो अरहस्येनं शमयितुमलम् अरहस्येनं शमयितुमलम् वारिधारा सहस्रै वारिधारा सहस्रै आपन्नार्ती प्रशमन फला अपन्नार्ति प्रशमन फला संपदो योत्तमानां संपदो योत्तमानां ये संरम्भो भंगायतस्मिन् स्वांगभंगायतस्मिन् मुक्ताध्वानं सपदि शरभा मुक्ताध्वानं सपदि शरभा लंघये युर्भवन्तम् तान् कुर्वीथास्तु मूलकरका वृष्टिपातावकीर्णान् वृष्टिपातावकीर्णान् केवानस्युः परिभवपदं केवानस्युः परिभवपदं निष्फलारम्भयत्नं निष्फलारम्भयत्नं तत्र व्यक्तं दृशदि चरणा तत्र व्यक्तं न्यासमर्धेन्दुमौले शश्वत्सिद्धै उपचितबलिम् सस्वसिद्धै उपचितबलिं सस्वसिद्धै उपचितबलिं भक्तिनम्राः परीया भक्तिनम्राः परीया यस्मिन् दृष्टे ऊर्ध्वमूर्धो
कल्पेष्यन्ते स्थिरगणपद प्राप्तये शब्दायन्ते शब्दायन्ते मधुरानिलये शब्दायन्ते केच संरक्ताभिस्त्रिपुर विजयो गीयते किन्नरीभिः गीयते किन्नरीभिः निर्हादास्ते मुराज इव चेत् निर्हादस्ते मुराज इव चेत् कन्दरेषो ध्वनि स्यात् कन्दरेषो ध्वनि स्यात् संगीतार्थो ननु पशुपते संगीतार्थो ननु पशुपते तत्र भावी समग्रह कालयाद्रे उपतटमते प्राले तांस्तां विशेषां रम्यतांस्तां विशेषां हंसद्वारं भृगुपतियशो हंसद्वारं भृगुपतियशो गत्वा चोर्ध्वं दशमुखभुजो गत्वा चोर्ध्वं दशमुखभुजो श्वासेता प्रस्थसन्धे श्वासेता प्रस्थसन्धे कैलासस्य त्रिदशवनिता कैलासस्य त्रिदशवनिता दर्पणस्यातिथि स्या दर्पणस्यातिथि स्या शृङ्गोच्छायै कुमुदविषदै स्थिताखं योवितस्य स्थिता
राशीभूताः प्रतिदिनमिव राशीभूताः प्रतिदिनमिव त्र्यम्बकस्याट्टहासः पश्यामि त्वयि तटगते उत्पश्यामि त्वयि तटगते स्निग्धभिन्नाञ्जनाभे सद्यः कृत्ता द्विरददशना सद्यः छेदगौरस्य तस्य अन्सन्यास्ते सतिहलभृतो अन्सन्यास्ते सतिहलभृतो मे च केवाससीव मे च केवाससीव बोले हे त्वातास्मिन् भुजगवलयम् हित्वा तास्मिन् भुजगवलयम् शम्भुनादात्तहस्ता शम्भुनादात्तहस्ता क्रीडाशैले यदि च विचरे क्रीडाशैले पादचारेण गौरी पादचारेण गौरी भंगी भक्त्या विरचित वपु भंगी भक्त्या विरचित वपु स्तंभितांतर सोपानत्वं कुरु मणितट सोपानत्वं कुरु मणितट रोहणायाग्रयायी रोहणायाग्रयायी तत्रावर्षं वलय कुलिशो तत्रावश्यं वलय कुलिशो घटनोद्गीर्णतोऽयं घटनोद्गीर्णतोऽयं नेष्यन्ति त्वां सुरयुवतयो नेष्यन्ति ताभ्यो मोक्षास्तव यदि सखे धर्मलाभ्यस्य न स्यात् धर्मलाभ्यस्य न स्यात्
डालो लास्रवण परुषे क्रीडालो गर्जितैर्भाययेस्ता हेमां भोज प्रसविष हेमां भोज मानसस्याददान कुर्वन् कामं क्षणमुखपट प्रेते वैरावतस्य प्रेते वैरावतस्य धुन्वन् कल्पद्रुमकिसलय धुन्वन् कल्पद्रुमकिसलय अंशुकानि नानाचेष्टैर्जलदललितैर्नानाचेष्टैर्जलदललितैः निर्विशेषतम् तस्योत्संगे प्रणयिनैव तस्योत्संगे स्रस्तगङ्गादुकूलां स्रस्तगङ्गादुकूलां न त्वं दृष्ट्वा न पुनरलकाम् व्यास्यसे कामचारिन् व्यास्यसे कामचारिन् यावत् काले वहति सलिलो जालग्रथितमलकम् कामी